श्रुताः स्युः तत्र यदा भगवत्याः सीतायाः अपहारः जातः तदा भगवान् श्री रामः लक्ष्मणेन सह भगवती अन्वेष्टुं गच्छति। तदानीं मार्गे सुग्रीवस्य स्थानम् आसीत्। सुग्रीवस्य समीपे हनुमान् तिष्ठति स्म। तदानीं तत्रत्यैः सुग्रीवस्य समीपवर्तिभिः वानरभटैः चिन्तितं यत् एते के आगच्छन्ति, अर्थात् एतौ रामलक्ष्मणौ कौ इति तेषां मनसि विचारः समुत्पन्नः। तदानीं तयोः द्वयोः परिचयं प्राप्तुम् अयं हनुमान् ब्राह्मणस्य भूषां धृत्वा तत्र गच्छति। परिचयं प्राप्तुम् अयं हनुमान् संस्कृतेन वार्तालापं करोति। संस्कृतेन वार्तालापं करोति इत्यर्थं वाल्मीकिः भगवतः रामात् मुखात् निश्रितं वचनम् इदं भवति। हनुमत् विषये भगवान् श्री रामः वदति, किं वदति? नूनं व्याकरणं कृष्णम् अनेन अधीतं। नूनं व्याकरणं कृष्णम् अनेन अधीतं। बहुव्याहरता अनेन न किञ्चित् अपभाषितम् इति भगवता श्रीरामचन्द्रस्य मुखात् वचनं निस्सारितं वाल्मीकिना। तर्हि एतस्य कः अभिप्रायः? नूनं व्याकरणं कृष्णम् अनेन बहुधा श्रुतम्। अनेन हनुमता बहुधा नूनं कृष्णं व्याकरणं श्रुतम्। बहुव्याहरता अनेन हनुमता बहु संस्कृतभाषया व्याहरता न किञ्चित् अपशब्दितं न किञ्चित् अपभाषितम् इति। अर्थात् एकः अपि दुष्टः शब्दः हनुमता न प्रयुक्तः इति भगवान् श्रीरामः हनुमत् विषये वदति। तर्हि कः अभिप्रायः? इयं भाषा कदाचित् अस्माकं भारतीयानां व्यवहारभाषा आसीत् इत्यत्र नास्ति संशयः। अन्यदपि दृष्टान्तम् अस्माभिः दातुं शक्यते। यदा हनुमान् लङ्काम् अवतीर्य जगदम्बायाः सीतायाः समीपम् अगच्छत्, तदानीं स्वीयं परिचयं दातुं हनुमान् चिन्तितवान्। अशोकवाटिकायाम् उपविष्टा भगवती सीता कथं वा आत्मानं परिचयं प्रस्तौमि इति हनुमतः मनसि आगतम्। तदा वाल्मीकिना हनुमतः मुखात् निस्सारितं वचनमिदं भवति। यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृताम्। यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृताम्। रावणं मन्यमाना मां सीता भीता भविष्यति। कः अभिप्रायः? हनुमान् चिन्तयति, यदि संस्कृतां द्विजातिरिव वाचं प्रदास्यामि, यदि संस्कृतभाषया अहं व्यवहारं विधास्यामि, तर्हि कदाचित्, यतोहि रावणः द्विजातिकुलसमुत्पन्नः, अतः सोऽपि संस्कृतभाषायां व्यवहरति स्म इति एतेन व्याख्यानेन ज्ञातुं शक्यते। तर्हि यदि संस्कृतेन अहं व्यवहारं भगवत्याः सीतायाः पुरतः करिष्यामि, तदानीं कदाचित् इयं सीता रावणं मन्यमाना अहं रावणः इति मन्यमाना सीता भीता भविष्यति
इति हनुमान् चिन्तयति। एतेन व्याख्यानेन किम् आयाति? तत्र इयं या देववाणी अस्ति, इयं या गीरवाणी अस्ति, सा अस्मदीया प्राचीना भाषा आसीत् इत्यत्र इदं गमकमस्ति, इदं प्रमाणमस्ति। तर्हि अधुना नास्ति, तत्र किं कारणं? किञ्चित् विचारयामः।